ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम ऋषिभ्यो मन्त्रकृद्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परादुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासगुं शिवामदस्तां जुष्टान् देवेभ्यः शर्ममेध्यौ शर्म पृथिवी शर्म विश्वमिदं जगतु शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मां महाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुध्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ शन्नो वातः पवता मातरिस्वा शन्नस्तपतु सूर्यः अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिदीयतां शमुषा नो व्यच्युतु शमादित्यबुधेतु नः शिवानस्यन्तमा भव सुमृडीका सरस्वती माते व्योमसन्दृशीं इडायै वास्त्व शिवास्तु मद्वा आस्तु मन्तो भूयास्ममा वास्तो ओश्चित्मह्य वास्तु स भूयाद्यो ओस्मान् द्वेष्टियञ्च वयं दिस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठाया आश्चित्मह्य प्रतिष्ठः स भूयाद्यो योऽस्मान् द्वेष्टियञ्च वयं दिस्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दोत ईयसे द्वाविमौ वातौ वात आसिन्दोरापरावतः दक्षं मे अन्य आवातु पराण्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो मह आवह वात आवातु भेषजं शम्भोर्मयो भूर्णो हृदे प्रण आयोगुं शितारिषतो यन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्सा स्वहां सह यन्मे अस्ति तेनां भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तान् देवतां प्रपद्ये स्मानमाखणं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अवुर्वन्तरं बृहदग्नयः पर्वताश्च यया वातः स्वस्त्या स्वस्तिमान्तया आस्वस्त्या स्वस्तिमानसानि प्राणाप्राणो मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मयि मेधां मयि प्रजां मय्यग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु दुभिरक्तुविपरिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्ता मदितिः सिन्धुः पृथिवीवदध्योः कयानश्चित्र आभुवदूती सदा वृतः सखा कया च चिष्ठया वृतां कस्त्वा सत्यो मदानां मगुं हिष्टो मत्मस्सदन्धसः दृढाचिदारुजे वसूम् अभीषुणः सखीनामविताजरित्रोणाम् शतं भवास्यूतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेदार्षयो नाधमानाः अपध्वान्तमो ऊर्निः पूर्दिचक्षुर्मुमग्ध्यस्मान्निदयेव बद्धान् शन्नो देवीरभिष्ठय आपो भवन्तु पीतये
शय्योरभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीर्षर्षणीनाम् आपो याचामि भेषजं सुमित्राण आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च वयं दिस्मः आपो इष्टामयो भुवस्तानवोज्ये दधातनां महेरनाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वदाम् आपो जनयदाचनः पृथिवी शान्ता सागिणा शान्ता सामे शान्ता शुशुगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुशुगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता शुशुगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तर्दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिम् आदित्यः शान्तिः चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिं रजाः शान्तिरश्वः शान्तिपुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तया हगुं शान्त्या सर्वशान्त्या मह्यं द्विपदेषु चतुष्पदेश शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रेश्च ह्रेश्च दतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाग्रश्रेश्च ह्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषदीनागुं रसेनोत्पद्यन्यशुं प्रजन्यस्य सुष्मेनो दस्तामृतागुम् अणुं तच्चक्षुर्देवहितं पुरस्ताच्चुक्रमुच्चरतु पश्येम शरदस्यतं जीवेम शरदस्यतं नन्दाम शरदस्यतं मोदाम शरदस्यतं भवाम शरदस्यतगुं शृणवाम शरदस्यतं प्रभ्रवाम शरदस्यतमजीतास्याम शरदस्यतं जोक्षसूर्यं दृशे य उदघान्महतोर्नवाद्विभ्राजमानः शरीरस्य मध्या समा वृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्तो ब्रह्मण आवपनमसि दारितेयं पृथिवी ब्रह्मणा मही दारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगुं सदेवां यदहं वेद तदहं धारयानि मामद्वेदो दिविस्त्रसतु मेधामनीषे मा विशतागुं समीची भूतस्य भव्यस्यावरुद्ध्यै सर्वमायुरयानि सर्वमायुरयानि आभिर्गेर्भिर्यदतो नवो नमाप्यायय हरिवो वर्धमानः यदास्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अदते स्यामा ब्रह्म प्रावादिस्म तन्नो माहासीतु ॐ शान्तिः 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 ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्धनं च ॐ शान्तिः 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 ॐ तच्चैयोरावृणीमहे गातुयज्ञायां गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 ॐ शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः